ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र एकषष्टितमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे वयं सर्वादौ तत्र पठितवन्तः यत् ङसिङसोश्च इत्यत्र कुतः यथासङ्ख्यनियमः न प्रवर्तते, यथासङ्ख्यमनुदेशस्समानम् इति नियमः कुतः तत्र न प्रवर्तते इति। तत्र उक्तं यत् यथासङ्ख्यमनुदेशस्समानां स्वरितेन इत्येवं रीत्या अस्माभिः सूत्रद्वयस्य पदच्छेदः अवगन्तव्यः। ततश्च यत्र तत्र स्वरितत्वं प्रतिज्ञातं तत्रैव संख्यनियमः प्रवर्तते इति यथासङ्ख्यसूत्रभाष्ये भाष्यकारेण उक्तं भवति। पाणिनेः अच्चघेः अपि च किञ्च तद् पाणिनेः अच्चघेः किं तत्सूत्रम् उपसर्गे घोः किः इति सूत्रद्वयमपि तत्र प्रमाणं भवति इति। एवं किल इति एते विषयाः, अयं विषयः कश्चन विशिष्टः अस्माभिः गतपाठे ज्ञातः। तदनन्तरम् अच्चघेः इति सूत्रमेव पठितं। तस्य इदुभ्याम् उत्तरस्य ङेरौत् स्यात् घेः अन्तादेशश्चाकारः इति सूत्रार्थः दृष्टः। ततः पूर्वं हर्योः हरीणाम् इत्यादीनि रूपाणि साधितानि। सप्तमी विभक्तेः एकवचने हरि ङे इत्यवस्थायां ङि इत्यस्य स्थाने औ इति आदेशः, हरि इति इकारस्य स्थाने अकारादेशः, तदनन्तरं वृद्धिः हरौ इति रूपं साधितं। द्विवचने हर्योः, बहुवचने च हरिषु इति रूपं तत्र साधितम्। एवमेव अन्येपि इकारान्तपुल्लिङ्गशब्दाः श्रीपति अग्नि रविकव्यादयः भवन्ति इत्यपि तत्र अस्माभिः दृष्टम्। तदनन्तरं तत्र अग्रिमं सूत्रम् अस्माभिः पठितम् अनङ्सौ इति। तस्य अर्थः दृष्टः सख्युः अङ्गस्य अनङादेशः स्यात् असम्बुद्धौ सौपरे इति अर्थः तस्य दृष्टः। ततश्च तत्र निच्च इत्यनेन अन्तादेशश्च सः भवति इत्यपि मूले एव उक्तं। सखि इत्यत्र यः इकारः तस्य स्थाने अस्माभिः अनङादेशो विहितः। सम्यक्। ततश्च तत्र उपधः कार्यं किञ्चन कर्तव्यं वर्तते। तदर्थम् अतो अलोन्त्यात् पूर्व उपधः इति उपधः संज्ञाविधायकं सूत्रमपि पठितं। तस्य अन्त्यात् अलः पूर्वः वर्णः यः भवति सः उपधः संज्ञको भवति इति अर्थः अस्माभिः तत्र दृष्टः। तत्र व्याख्यायां मूले अनुक्ताः अपि केचन विचाराः दृष्टाः। यत् प्रकृते अलः इति पदस्य ग्रहणं कुतः कृतं वर्तते। तत्र आस् इति सङ्घातात् पूर्वषकारस्य उपधात्वं यथा न स्यात्, अन्यथा षकारस्यैव इकारादेशः स्यात्, शास इति ङलोः इत्यनेन षष्ठितिरूपं न स्यात्। एवमेव वर्णग्रहणं कुतः इति चेत् तत्र अन्त्यात् प्राक्तनस्य समुदायस्य एव उपधात्वं यथा न स्यात्, अन्यथा शा इति समुदायस्य एव इकारादेशः स्यात्, अनिष्टानि रूपाणि च लब्धानि स्युः। किञ्च तथा वर्णग्रहणाभावेपि अलोन्त्यपरिभाषया आकारस्य इकारादेशः
भवितुम् अर्हति इत्यपि तत्र न वक्तव्यं, यतोहि अन्यः तत्र कश्चन नियमः कृतः वर्तते यत् अनर्थके अलोन्त्यविधिः न भवति। अनर्थके अलोन्त्यविधिः कुतः न भवति इति तु वयम् अनुपदमेव अग्रिमप्रकरणेषु क्वचित् पठिष्यामः। परन्तु सद्यः अनर्थके अलोन्त्यविधिः न भवति इति कृत्वा प्रकृते अलोन्त्यस्य इत्यनया परिभाषया एव निर्वाहः कर्तुं नैव शक्यते। अतः अत्र अस्माभिः वर्णग्रहणं सूत्रे कर्तव्यमेव पूर्व इत्यस्य विशेष्यभूतं यत्पदं गृहीतं वर्तते इति एतावान् विषयः अस्माभिः गते पाठे पठितः। अयञ्च एकषष्टितमः पाठः अस्माकं गतपाठः प्रवृत्तः। गतपाठस्य अन्ते व्याख्यायाः च पङ्क्तिः इत्थम् आसीत्, न च अलोन्त्यपरिभाषया आकारस्यैव ईकारो भवति इति वाच्यं। नानर्थके अलोन्त्यविधिः इति तन्निषेधात् इति अस्माभिः तत्र पठितम्। इतः अग्रे अधुना अस्माभिः पठनीयं वर्तते। अग्रिमं सूत्रम् अत्र आरब्धव्यं वर्तते। अलोन्त्यात् पूर्व उपधः इति सूत्रस्थस्तु विचारः अस्माभिः सर्वोऽपि तत्र कृतः एव। अतः इदानीं षष्ठाध्यायस्य चतुर्थः यः पादः तन्मुखाः वयम् इदानीं भवामः। तच्च सूत्रं षष्ठाध्यायस्य चतुर्थपादस्य अष्टमम् एव सूत्रं भवति। तच्च एवम्: सर्वनामस्थाने चासम्बुद्धौ इति भवति। अत्र सूत्रे पदच्छेदः सर्वादौ अस्माभिः कर्तव्यः। तत्र सर्वनामस्थाने इति सप्तम्यन्तं पदं, सप्तमी विभक्तेः एकवचनान्तं पदं भवति। च इति अव्ययपदं भवति। असम्बुद्धौ इति सप्तम्यन्तं पदं भवति। सप्तमी विभक्तेः एकवचनान्तमिदं भवति। प्रकृते न सम्बुद्धिः असम्बुद्धिः, तस्याम् असम्बुद्धौ एवं रीत्या नञ्तत्पुरुषसमासः ज्ञेयः। ततश्च तत्र किं किम् अत्र अनुवर्तते तदस्ति ज्ञातव्यं। तत्र व्याख्याता अस्ति कथयन् नोपधायाः इति सूत्रमनुवर्तते। समीचीनं। तत्समग्रं सूत्रमेव अत्र अनुवर्तते। तत्र कथयति नाम तस्मिन् सूत्रे नोपधायाः इति, ततः न उपधायाः इति पदद्वयं किल अनुवर्तते। तत्र न इति निषेधार्थं न, परन्तु तस्य भिन्नः एव अर्थः कथयति न इति लुप्तषष्ठीकं पदम् इति। नाम इदं लुप्तषष्ठीकं, नाम अत्र षष्ठी लुप्ता वर्तते इति भावः। षष्ठ्याः लोपः अत्र जातो वर्तते इति भावः। एवं किल। कथयति तेन अङ्गस्य इति अवयवषष्ठ्यन्तं विशेष्यते। अङ्गाधिकारे इदं सूत्रं पठितं वर्तते। षष्ठाध्यायस्य प्रथमपादस्य प्रथमं सूत्रम् अङ्गस्य इति अस्माभिः अस्मिन् प्रकरणे एव तद् अधिकारसूत्रं पठितं वर्तते। सम्यक्। अङ्गस्य इति अवयवषष्ठ्यन्तम् अत्र आयाति, तद् विशेष्यते, विशेषष्यते इति जातमस्ति मम पुस्तके, तद् परिष्करणीयं। विशेषष्यते इति नास्ति, विशेष्यते इत्येव वर्तते। समीचीनं। ततः कथयति तदन्तविधिः भवति। नकारान्तम् अङ्गम् इति किमपि लप्स्यते सूत्रार्थे। नकारान्तस्य अङ्गस्य न इति व्यञ्जनं यस्य अन्ते इति भावः। अन्यदपि अत्र किमपि अनुवर्तते। किमनुवर्तते तत् कथयन् अस्ति। ढ्रलोपे इत्यतः दीर्घ इत्यनुवर्तते सन्धिप्रकरणे। ढ्रलोपे पूर्वस्य दीर्घोणः इति सूत्रं सुष्ठु पठितं। तस्मात् सूत्रात्
प्रकृते दीर्घ इत्यस्य अनुवर्तनं भवति इति भावः। समीचीनं। तदाह अतः एतावत् सर्वम् अपि मनसि कृत्य अत्र सूत्रार्थकथनाय उपक्रमते। किं पश्यन्तु मूले नान्तस्य इत्यादिना मूले पश्यन्तु। नान्तस्य उपधायाः दीर्घः स्यात्। नान्तस्य नाम नान्तस्य अङ्गस्य इति भावः। अङ्गञ्च किं यस्मात् प्रत्ययः विधीयते, यस्मात् प्रत्ययविधिस्तदा तदादिप्रत्ययङ्गम् एवं खलु इति अस्माभिः पठितम्। अग्रे सूत्रार्थः पठितः एव। नान्तस्य उपधायाः दीर्घः स्यात् असम्बुद्धौ सर्वनामस्थाने इत्यपि समर्थव्यम्। सर्वनामस्थानसंज्ञकः प्रत्यय एव परतः अपेक्षितः। सर्वनामस्थानसंज्ञके प्रत्यये परत एव अयं विषयः प्रवर्तते सर्वनामस्थाने च असम्बुद्धौ इति। सम्यक्। अपि च सम्बुद्धिभिन्नसर्वनामस्थानसंज्ञकः परतः प्रत्ययः परतः अपेक्षितः, तदपि स्मर्तव्यम्। एवं किल। अतः तत्र अस्माकं सविधे यद्यदपेक्षितं तत्तत् सर्वमपि वर्तते सखन् सु इत्यवस्थायां। यतो हि अस्माभिः यः सुप्रत्ययः विहितः वर्तते अत्र सः न सम्बुद्धिसंज्ञकः। समीचीनम्। अतः कथयति सखान् स इति स्थिते नाम दीर्घः कृतः। उपधा कः सखन् इत्यत्र नकारात् पूर्वं यः अ इति वर्णः सः उपधात्वं भजते एवं खलु। एवं किल। तस्य दीर्घः अनेन सूत्रेण केन सर्वनामस्थाने च असम्बुद्धौ इत्यनेन सखान् स इति स्थितिः जाता वर्तते। लक्ष्यं तु अस्माकं सखा इति वर्तते। सखीशब्दस्य पुल्लिङ्गे एव सखीशब्दः इकारान्तः। यस्तु स्त्रियां श्रूयते सः तु सखी इति दीर्घ ईकारान्तः प्रयुज्यते। सम्यक्। तर्हि सखा इति लक्ष्यं साधनीयं वर्तते। तत्र सखान् स इति स्थितिः लब्धा वर्तते। अतः कथयति सखान् स इति स्थिते अप्रुक्तकार्यं वक्ष्यन् अप्रुक्तसंज्ञाम् आह। अधुना अत्र अप्रुक्तकार्यम् अग्रे वक्तव्यं वर्तते। अप्रुक्तकार्यं किम्? अप्रुक्तकार्यं वर्तते सखान् इत्यस्मात् परतः वर्तते यः सुप्रत्ययस्य स इति वर्णः तस्य लोपो भवतु इत्यप्रुक्तकार्यम्। परन्तु तदर्थं किन्नाम अपृक्तम् इति खलु आदौ ज्ञेयम्। अपृक्तत्वं नाम किं तदादौ यदि स्फुटं स्यात् तर्हि अपृक्तकार्यस्य करणे अपि क्लेशो न भविष्यति। अग्रे शास्त्रे सर्वत्रापि क्व अपृक्तकार्यं भवितुमर्हति क्व च न भवितुमर्हति इत्यपि स्पष्टता भविष्यति। यतो हि अपृक्तकार्येषु लोपोऽपि अन्यतमः। अतः अपृक्तसंज्ञकमाश्रित्य लोपः यदि कर्तव्यः तर्हि किन्नाम अपृक्तत्वम् इति आदौ अस्माभिः ज्ञातव्यम्। अतः तदर्थम् अधुना अग्रे अत्र सूत्रम् अस्ति आरभ्यमाणम्। तच्च वर्तते एवं। मूले भवन्तः द्रष्टुं शक्नुवन्ति। व्याख्याता तस्य आरम्भं कुर्वन् वर्तते अपृक्तः इति उक्त्वा। मूले पश्यन्तु अपृक्त एकाल् प्रत्ययः इति। तत्र अपृक्तः इति प्रथमान्तं पदं भवति। प्रथमाविभक्तेः एकवचनान्तं पदं भवति।
अग्रे एकाल् इति पदविषये कथयति व्याख्याता। तत्र पश्यन्तु, एकाल् इति कर्मधारयः। एकाल् इति कर्मधारयसमासः, नाम एकाल् इत्यस्मिन् कर्मधारयसमासो भवति इति भावः। एकश्चासौ अल् च इत्येवमेव विग्रहः खलु कर्तव्यः। एवं कर्मधारयश्चेत् एवमेव विग्रहः युज्यते। एकश्चासौ अल् च एकाल् इति। समीचीनम्। ततः तत्र उच्यते अग्रे व्याख्यात्र, अत्र एकशब्दः असहायवाची एकशब्दः अत्र असहायवाची वर्तते। एवं खलु, न तु संख्यावाचकः न च अन्यवाचकः, न तत्र प्रधानवाचकः। नाम एकः असहायः, तस्य साहाय्याय अपरः कोऽपि नास्ति अल्। तादृश एक एव अल् अपेक्षितः, तावदेव। सम्यक्। कुतः अयमर्थः? अग्रे उच्यते, एके मुख्यान्यकेवलाः इत्यमरः इति। अमरकारः स्वतः कथयति, नाम स्वतः नाम वाङ्मये यथा प्रयोगः दृष्टः तेन, अतः तस्य एकशब्दस्य अर्थाः सङ्कलिताः। कथयति, स इत्यस्य अप्रुक्तसंज्ञायाम्, अर्थात् सखा न स इत्यवस्थायां प्रत्ययोऽपि वर्तते। कः? सु। सु इत्यत्र एक एव अल् भवति इति वयं जानीमः। उकारस्तु तत्र इतसंज्ञकः भवति, तस्य च इतसंज्ञा प्रयोजनम् अस्माभिः पूर्वम् अनुपदमेव पठितं, विस्तरेण च पठितं। सु अर्थात् केवलः एकः वर्णः स इति। अनुबन्धयोजनं तु भिन्नप्रयोजनकं, तच्च अस्माभिः पूर्वं पठितमेव। सम्यक्। तर्हि एतावता किं जातं? स इत्यस्य अप्रुक्तसंज्ञा प्रवृत्ता। सूत्रार्थः अवलोक्यतां। सूत्रार्थः यद्यपि ज्ञातः एव, तथापि नाम सूत्रेषु सूत्रार्थः सन्निहितः अत्र भवति। प्रथमाध्यायस्य द्वितीयपादस्य 41तमम् इदं सूत्रं भवति इत्यपि वयं स्मः पश्यन्तः। तत्र कथयति, एकाल् प्रत्ययः यः सः अप्रुक्तसंज्ञः स्यात् इति। एवं खलु, तस्य अप्रुक्तसंज्ञा भवति, नाम एकाकी असहाय, तस्य साहाय्याय अपरः अल् एव न भवति तत्र, तस्मिन् प्रत्यये एक एव अल् तत्र स्यात्। तादृशः सुप्रत्ययः अत्र लब्धः एव वर्तते, यस्य च स इति लभ्यते, तस्य तत्र अप्रुक्तसंज्ञा भवति इति भावः। समीचीनम्। इति अप्रुक्तसंज्ञा प्राप्ता। तर्हि अप्रुक्तसंज्ञा प्राप्ता किं तेन इति चेत्, अप्रुक्तसंज्ञकस्य लोपो भवति। स च लोपः अग्रे यत् सूत्रं वर्तते तेन सूत्रेण वक्ष्यते। अतः अग्रिमं सूत्रम् अस्माभिः अत्र भवति पठनीयम्। वयम् इदमपि स्मः पश्यन्तः यत् अप्रुक्तसंज्ञाविधानं तावत् प्रथमे पादे, क्षन्तव्यः, प्रथमे अध्याये, तत्र द्वितीये पादे। तस्य फलं तु इदानीं षष्ठाध्याये दृश्यमानं वर्तते। यद्यपि षष्ठाध्याये एव तस्य अथवा तस्याः अप्रुक्तसंज्ञायाः फलमिति न, अन्यत्रापि भवितुमर्हति, परन्तु सद्यः अस्माकं पुरतस्तु षष्ठाध्याये अप्रुक्तसंज्ञायाः लोपाख्यं फलं यद्वर्तते तदुपस्थितं वर्तते। समीचीनम्। तत्र सूत्रम् इत्थम् अस्माभिः पूर्वम् असकृत् श्रुतम् इदं सूत्रं। तत्र व्याख्यासु मूले वा
प्रक्रिया क्रमानुरोधेन, परन्तु प्रकृते इदं सूत्रम् अधुना अस्माभिः पठ्यमानं वर्तते। सूत्रमेवं हल्ङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हल्, पुनः वदामि, हल्ङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इति। सर्वादौ सूत्रस्य पदच्छेदः ज्ञेयः। सूत्रे प्रथमं पदं भवति हल्ङ्याभ्यः, पञ्चमी विभक्तेः बहुवचनान्तमिदं पदं भवति प्रथमं पदं। द्वितीयं पदं भवति दीर्घात्, दीर्घ इति शब्दस्य पञ्चम्यन्तं, पञ्चमी विभक्तेः एकवचनान्तमिदं भवति। तृतीयं पदं भवति सुतिस्य पृक्तम् इति, प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तम् एवम् एकवचनान्तम् इदं भवति। ततः हल् इति चतुर्थं पदं भवति। इदमपि प्रथमाविभक्तेः एकवचनान्तं पदं भवति। समीचीनम्। प्रकृतसूत्रं प्रति तत्र लोपो व्योर्वलि इत्यस्मात् लोप इत्यनुवर्तते, तद् वक्ष्यति व्याख्याता पश्चात्। अन्यथा अन्यः सर्वोऽपि सूत्रार्थः अत्र सूत्रे एव सन्निहितः वर्तते। लोप इत्यस्य एकस्य शब्दस्य अनुवृत्तिः अस्माभिः प्रकृते ग्राह्या वर्तते। समीचीनम्। पदच्छेदः ज्ञातः, अनुवृत्तिः ज्ञाता, वक्ष्यते च व्याख्यात्रा। इदानीं सूत्रार्थस्य करणाय किं किम् अत्र इतोपि अपेक्षितं तद् ज्ञेयं। तदर्थं सूत्रे विद्यमानं यत् समस्तं पदद्वयं तस्य विग्रहः ज्ञेयः। तत्र हल्ङ्याभ्यः इत्युच्यते। तत्र विग्रहः एवं हल् च ङीप् च आप् च हल्ङ्यापः तेभ्यः हल्ङ्याभ्यः हल्ङ्याभ्यः। पकारान्तः शब्दः भवति हल्ङ्यापु, तस्मात् हल्ङ्याभ्यः एवं रीत्या पञ्चम्यन्तम् अत्र वर्तते। इतरेतरयोगद्वन्द्वसमासः अत्र भवति। समीचीनम्। ततः अत्र सुतिस्य पृक्तम् अस्य विग्रहः द्रष्टव्यः। एवं किल, सुश्च तिश्च सिश्च सुतिसि, एवं खलु। बालमनोरमाकारस्तु सुतिसि इति पृथक् पदं मन्वते वा इति द्रक्ष्यामः। तं यदा पठन्तः गच्छामः तदा द्रक्ष्यामः। सद्यः सामान्येन अस्य अत्र विग्रहं कुर्मः। सुश्च तिश्च सिश्च सुतिसि, सुतिसिनः अपृक्तं सुतिस्य पृक्तम्, एवमपि अत्र विग्रहः कृतः दृश्यते विद्वद्भिः। सुश्च तिश्च सिश्च सुतिसि समाहारद्वन्द्वः, नपुंसकलिङ्गम् एकवचनं, तस्य षष्ठीविभक्तेः एकवचने सुतिसिनः, सुतिसिनः अपृक्तं सुतिस्य पृक्तं। षष्ठी तत्पुरुषसमासः अत्र। ततः अपि पूर्वं समाहारद्वन्द्वसमासः खलु विहितः। समाहारद्वन्द्वगर्भषष्ठी तत्पुरुषसमासोऽत्र वर्तते इति भावः। समीचीनम्। अस्तु, विग्रहोऽपि ज्ञातः। इदानीं व्याख्याता किं कथितः पश्यामः। सोऽपि आदौ विग्रहं कथयन् अस्ति। हल् च ङी च आप् च इति द्वन्द्वः दिग्योगे पञ्चमी, अर्थात्
अन्यारादितरते दिक्छब्दान् चूत्रपदाजा हि युक्ते इति दिग्योगपञ्चमी अत्र वर्तते। का दिक् स्वीकर्तव्या? प्राक्तनी वा परतः विद्यमाना वा दिक् स्वीकर्तव्या इति चेत् तं विषयमादाय तस्मादित्युत्तरस्य इति सूत्रम् आगत्य अस्माकं कृते बोधयति। पञ्चमीनिर्दिष्टस्य एवं खलु विधीयमानस्य अव्यवहितस्य परस्य कार्यं पञ्चमीनिर्दिष्टस्य अव्यवहितस्य एवं खलु तदेव तत्र उक्तं परमित्यध्याहार्यम्। अतएव परम् इति अध्याहारद्वारा लभ्यते। नाम वस्तु अध्याहारः नाम सा परिभाषा अत्र आगत्य उपतिष्ठते। तया परिभाषया अत्र व्यवस्था उच्यते इति भावः। सम्यक्। ततः अग्रे कथयति समासैकदेशयोरपि ज्ञापोरेव दीर्घात् इति विशेषणम्। दीर्घात् इति एकवचने अस्ति खलु। तद् सूत्रे कस्य विशेषणं भवति इति चेत् हल्ङ्याभ्यः इत्यत्र ङी अपि च आप् इति पठितं खलु द्वयं, तयोरेव विशेषणं भवति। हलस्तु न तत् कथयति अग्रे, न तु हलः। कुतः? असम्भवात्। हल् इत्यपि नाम व्यञ्जनमपि कदापि दीर्घो ह्रस्वः प्लुतः वा भवितुमर्हति वा? न खलु सूत्रम्। ह्रस्वदीर्घादयः धर्माः अथवा ह्रस्वादयः धर्माः व्यञ्जनानां न। ऊकालोज्झ्रस्वदीर्घप्लुतः स्वराणामेव एते धर्माः भवन्ति। एवं किल। तर्हि ज्ञापोः एव विशेषणं दीर्घात् इति भवति। अर्थात् दीर्घात् ङी इत्यस्मात् तस्य ई अवशिष्यते। दीर्घात् आप् इत्यस्मात् तस्य आ इत्यवशिष्यते। किमर्थं स तु आदौ एव दीर्घः भवति वा न वा? तथापि उभयोरनयोः दीर्घविधानेन किं प्रयोजनं? तस्य किञ्चित् श्रवणम् अस्माभिः दीर्घात् जसि च इत्यत्र अपि कृतं। विशेषः कश्चन स्यात् यदि, तर्हि स तु अत्रापि द्रक्ष्यते अस्माभिः। समीचीनम्। अग्रे कथयति एवञ्च दीर्घात् इति द्वित्वे एकवचनम् आर्षं युक्तिं प्रदर्शयति। किं भोः, भवान् एकत्र कथयति यत् ज्ञापोः नाम ङी इत्यस्य आप् इत्यस्य च विशेषणं भवति तत्र दीर्घात् इति। तर्हि कथम् एकवचनं प्रयुज्यते? दीर्घाभ्याम् इति खलु वक्तव्यम्। इति चेत् एकवचनम् आर्षम्। आर्षत्वात् एकवचनस्य अत्र साधुत्वम् उच्यते। पर्यायार्थम् एकवचनम् इति वा अत्र समाधीयते। अर्थात् पर्यायेण दीर्घशब्दः एकवारं ङी इत्यनेन सम्बध्यते, ततश्च आप् इत्यनेन च सम्बध्यते इति भावः। समीचीनम्। इत्युक्तम्। ततः अग्रे कथयति हल्ङ्याभ्यः इत्यस्य सूतिसि आक्षिप्तप्रकृतिविशेषणतया प्रत्ययग्रहणपरिभाषया च तदन्तविधिः इति। तत्र तदन्तविधिः अत्र उच्यते। नाम सूत्रार्थकरणवेलायां वक्ष्यते हलन्तात् परं यौ दीर्घौ ज्ञापौ तदन्ताच्च तत् कथम् उच्यते चेत् तदेव कथयति। सूतिसि इति आक्षिप्त नाम सु कश्चन प्रत्ययः, ति इत्यपि कश्चन प्रत्ययः, सि इत्यपि कश्चन प्रत्ययः। प्रत्ययग्रहणं कृतं चेत् तर्हि तत्र प्रकृतिः आक्षिप्यते।
एवं खलु प्रत्ययग्रहणेन प्रकृतेः अर्थः आक्षेपात् लभ्यते। यतः प्रत्ययश्चेत् क्वचित् तर्हि प्रकृतिरपि भवत्येव वा न वा। अतः तदेव उच्यते सूतिसि आक्षिप्त नाम सूतिसि इति एतैः आक्षिप्ता या प्रकृतिः आक्षिप्तप्रकृतिविशेषणतया सा प्रकृतिः अत्र विशेषणभूता भवति। ततः कथयति प्रत्ययग्रहणपरिभाषया च नाम विशेषणतया नाम प्रकृतिः विशेषणरूपा यदि लब्धा तर्हि तत्र तदन्तविधिः भविष्यति। अथवा प्रत्ययग्रहणपरिभाषा का प्रत्ययग्रहणे यस्मात् स विहितस्तदादेस्तदन्तस्य ग्रहणम् इति। एवं खलु तया परिभाषया च तदन्तविधिः भवति। सम्यक्। ततश्च नाम तदन्तविधिं पुरस्कृत्य अत्र कमर्थं प्राप्नुयाम तद् अग्रे कथयति। ततश्च हलन्ताच्च दीर्घज्ञावन्ताच्च परमिति लब्धम्। अर्थात् हल् यस्य अन्ते तस्मात् परतः ङि अपि च आप् यस्य अन्ते वर्तते तस्माच्च परतः सु ति सि इति एते भवन्ति अपृक्तसंज्ञकाः तदा तेषां लोपो भवति। एवं खलु इति अर्थः आयास्यति इति अर्थः लप्स्यते। ततः पूर्वं सूतिसि इत्यत्र विग्रहम् अथवा समासविचारं कुर्वन्नस्ति व्याख्याता। कथं सूतिसि इति समाहारद्वन्द्वः अत्र समाहारो द्वन्द्वः वर्तते। अपृक्तम् इति हलिति च सामानाधिकरण्येन अन्वेति इति नाम सूतिसि इत्यस्य विशेषणं भवति अपृक्तम् इति एकम् अपरञ्च हल् इति अपरं विशेषणं भवति। अतः एव सामानाधिकरण्यम् उभयोः वर्तते इति भावः। तत्रापि उकारे इकारे च लुप्ते परिशिष्टः सकारः तकारश्च सूतिसि इत्यनेन विवक्षितः इति। अर्थात् सु इत्यस्य उकारः यदा लुप्तः भवति सि इत्यस्य इकारश्च यदा लुप्तः भवति ति इत्यस्य चापि इकारः यदा लुप्तः भवति तादृशः स त स अयं वर्णः क्रमशः अत्र विवक्षितः वर्तते। तदेव उक्तवान् इकारे उकारे च लुप्ते परिशिष्टः सकारः तकारश्च सूतिसि इत्यतः तकारश्च सूतिसि इत्यनेन विवक्षितः इति। सम्यक्। सु इत्यत्र तु उकारः इति संज्ञकः तस्य लोपः भवति तस्य लोपः इत्यनेन। ति इत्यत्रापि अग्रे लोपः वक्ष्यते इतश्च इति सूत्रं भवति। अपि च सः ति कुतः आगच्छति कः सः सर्वोऽपि अत्र ज्ञातो भविष्यति। सि इति कः ति इति कः तिप् इति प्रत्ययो वा अथवा क्तिन् इत्यस्य अवशिष्टः ति इति वा कः तद् ज्ञास्यते अचिरेण। सि इत्यनेन कः ग्राह्यः सिप् इति प्रत्ययस्य सि इति वा अथवा तत्र च्लेः सिच् इत्यनेन यः सिच् विकरणप्रत्ययः विधीयते तस्य स वा कः एषः स सोऽपि अग्रे विषयः स्पष्टतां यास्यति। अग्रे कथयति ततश्च हलित्यनेन सामानाधिकरण्येन विरुध्यते इति। नाम अपृक्तम् इत्यस्य हल् इत्यनेन सह सामानाधिकरण्येन विरुध्यते इति। यतोहि सु इत्यत्र स्वरोऽपि वर्तते खलु उ ति इत्यत्रापि स्वरः वर्तते इ किञ्च तत्र सि इत्यत्रापि स्वरः वर्तते इ। एवं खलु तर्हि कथं हल् इत्यनेन सामानाधिकरण्यम् एतेषां सर्वेषां स्यात्। अत्र तु त्रिषु अपि हलेव वर्तते इति नास्ति। त्रिषु अपि स्वरः दृश्यते क्वचित् इति संज्ञया लुप्यते क्वचित् इतश्च इत्यादिभिः सूत्रैः लुप्यते। अतः प्रकृते अनयोः यः
केवलः सकारः केवलः तकारः न अनयोः इति न, येषां यः केवलः सकारः केवलः तकारः केवलः सकारश्च यः वर्तते क्रमशः व्यञ्जनभूतः एक एव वर्णः सः अत्र सूतिसि इत्यनेन विवक्षितः वर्तते। तर्हि अत्रैव जिज्ञासा अपि स्यात् भवतां, तर्हि सूतुस् इत्येव कुतः न पठ्येत, कुतः सूतिसि इति पठितं, स्वरः कुतः तैः सह पठितः इति चेत् तस्यापि स्पष्टता अचिरेण अग्रे भविष्यति। एवं किल अग्रे कथयति व्याख्याता। लोपो व्योर्वलित्यतः लोप इत्यनुवर्तते, लोपः इत्यस्यापि प्रकृते अनुवर्तनं भवति इति भावः। समीचीनम्। अग्रे कथयति तच्च इह कर्मसाधनमाश्रीयते। नाम कर्मभूतं साधनं तद् इह वर्तते। एवं खलु। कुतः एवमुच्यते कथयति नाम कर्मसाधनत्वं नाम कर्मणः साधनम् इति वा अथवा कर्म चैतत् साधनं, कर्म वस्तुतः साधनं न भवति। साधनं तु साधकतमं भवति, एवं खलु, साधकतमं करणम्, एवं किल। तर्हि लोपः यः वर्तते तस्य कर्मसाधनत्वं वर्तते। कुतः लुप्यते इति लोपः कर्मणि घञ्, ओह् आम्, लोपः अत्र कर्म वर्तते इति भावः, तदेव कर्मरूपं साधनं वर्तते इति भावः। कर्मणि घञ् प्रत्ययः प्रकृते वर्तते इत्यर्थः। एवं खलु। तदा हलन्तात् परमित्यादिना एवं खलु। मूले पश्यन्तु, हलन्तात् परं दीर्घौ यौ ज्ञापौ तदन्ताच्च परं सूतिसि इत्येतद् अपृक्तं हल्लुप्यते। एवं खलु। हलन्तात् परम् अपृक्तं हल्लुप्यते इति एकं वाक्यं कर्तव्यम्। दीर्घौ यौ ज्ञापौ तदन्ताच्च परम् अपृक्तं हल्लुप्यते इति द्वितीयं वाक्यं कर्तव्यं। नाम सूत्रार्थं सरलतया कथम् अवगच्छन्तु इति कथयन्नस्मि। एवं किल। तच्च हलन्तात् परं यद् भवति तत् किं भवेत्, अथवा दीर्घौ यौ ज्ञावन्तौ तदन्ताच्च परं यत् लोपनीयं तत् किं भवेत् इति चेत् सूतिसि इत्येतद् अपृक्तं। नाम एतेषां ये स त स एते वर्णाः अवशिष्यन्ते हल् रूपाः, तेषां लोपः भवति इति भावः इति सूत्रस्य अर्थः। हल् लुप्यते, पश्यन्तु, तस्य लोपः भवति इति अर्थः। नाम कर्मभूतः लोपः अत्र वर्तते इति। अतः एव कर्मणि घञ् तत्र लोपयोर्वलि इत्यस्मात् लोपः इति यत् पदमायाति तत्र कर्मणि घञ् इत्युच्यते। अत एव समीचीनम् इति सूत्रार्थः। इतोपि सरलतया अवगन्तव्यं चेत् हलन्तः यः शब्दः यत् प्रातिपदिकं ततः परतः स त स एतेषु यदि कोऽपि वर्तते तस्य लोपः वर्तते, लोपः भवति। अथवा अपरत्र कुत्र अपरत्र क्व एतेषां त्रयाणां लोपः भवति यदा एते दीर्घ ङी अर्थात् स्त्रीप्रत्ययस्य यः इ अवशिष्यते तस्मात् परतः यदा एतेषु कोऽपि भवति, यद्यपि सु इत्यस्य स एव भवति, अन्यौ द्वौ न भवतः असम्भवात्, तद् अग्रे ज्ञास्यते। एवमेव दीर्घः यः स्त्रीप्रत्ययस्य आप् इत्यस्य सकाशात् लब्धः भवति आ, तस्मात् परतः अपि यदि सु त स सूतिसि इत्यनयोः इत्येतेषु कोऽपि यदि वर्तते तर्हि तस्यापि लोपः भवति इति सूत्रस्य अर्थः भवति। एवं खलु। लक्ष्यं मध्ये स्मारयन्नस्मि, यतः ततः पूर्वं महती काचित् चर्चा अत्र कर्तव्या वर्तते। लक्ष्यं नाम तदेव सखानस् इत्यत्र स्मः खलु। स इति सु इत्यस्य स इति लब्धः वर्तते खलु, अपृक्तसंज्ञकः, यस्य च अपृक्तसंज्ञा अस्माभिः अपृक्तयकालप्रत्ययः इत्यनेन कृता वर्तते। एवं खलु।
तस्य लोपः एतेन करिष्यते। सखान् इति अवशिष्यते नकारस्य न लोपः प्रातिपदिकान्तस्य इति पठितं यत् सूत्रं तेन सूत्रेण लोपः वक्ष्यते। एवं किल। स च स इत्यस्य लोपः एतेन सूत्रेण करिष्यते। परन्तु ततः पूर्वं सूत्रस्यास्य हल्ङ्यादि इति सूत्रस्य इतोपि सूक्ष्मतया परिज्ञानाय अवगमनाय प्रत्युदाहरणानि कानिचन उच्यमानानि वर्तन्ते व्याख्यात्रा मूलकारेणापि। व्याख्यात्रा तु व्याख्यानं तेषां क्रियमाणं वर्तते। एवं किल। अतः तानि इमानि प्रत्युदाहरणानि इदानीम् अस्माभिः सुष्ठुतया अन्तः सन्ति अवधारणीयानि। समीचीनम्। तत्र कथयति हल्ङ्याभ्यः किमिति व्याख्याता इङ्गितं करोति। मूले पश्यन्तु। हल्ङ्याभ्यः किं ग्रामणीः इति। हल्ङ्याभ्यः इति कुतः उच्यते? नाम हलन्तात् ण्यन्तात् आवन्ताच्च परतः यः हल्तस्य अपृक्तस्य लोपः भवति इति। यदिदं नोच्येत तर्हि किं स्यात्? अतः तत्र कथयति ग्रामणीः। एवं खलु। तत्र प्रश्नस्य आशयम् इतोपि स्फुटीकुर्वन् वर्तते व्याख्याता। पश्यन्तु। राम इत्यादौ अदीर्घान्तत्वान् न दोषयति प्रश्नः इति। वा न वा? राम इति न तु हलन्तत्वं भजते, न च ण्यन्तत्वं भजते, न च आवन्तत्वं भजते, न च कथमपि दीर्घत्वं भजते। अतः दोष एव नास्ति। तर्हि कुतः अत्र हल्ङ्यादिग्रहणं कर्तव्यम् इति पृच्छते। तर्हि तत्र उच्यते, भोः राम इत्येव लक्ष्यमस्ति वा? तथा नास्ति। तत्र तु एकवचनं सम्बुद्धिः, एङ्घ्रस्वा सम्बुद्धेः इत्यादि सर्वम् उक्तम्। अत्र अन्याः अपि व्यवस्थाः विवक्षिताः वर्तन्ते। अपरिमितः शब्दजालः। सर्वस्यापि शब्दस्य व्याख्या कर्तव्या नाम युगपत् तत्रापि सः कदाचित् अनन्तानां पुण्यानां कारणादेव काचित् चेतना उत्पद्यते अथवा जायते, शरीररूपं गृह्णाति। पाणिनिः आचार्यः यः अथवा तत्समः अन्यः वा, सः तादृशः योगी एव तत्र समर्थः। अतः रामशब्दः एव किं साधयितुं विवक्षितः अस्ति वा? अन्येषामपि शब्दानां व्यवस्था कर्तव्या खलु। अतः अतीव विचिन्त्य अत्र हल्ङ्याभ्यः इत्यस्य ग्रहणं कृतं वर्तते। भोः, यदि अत्र हल्ङ्याभ्यः इति ग्रहणं न क्रियेत तर्हि ग्रामणीः इति रूपं न सिद्ध्येत्। ग्रामणी इति अनिष्टं रूपं सिद्ध्येत्। ग्रामणी इति शब्दः कश्चन, तस्य सः शब्दः पुल्लिङ्गे प्रयुज्यते यदा, तदा पश्यन्तु। ग्रामं नयति इति विग्रहः। ग्रामणी इत्यस्य ग्रामणी इति शब्दस्य विग्रहः अस्ति उच्यमानः। ग्रामं नयति यः सः ग्रामणीः इति भवति। एवं खलु। कथयति णीयप्रापणे, नाम ग्राम इति कर्मण्युपपदे णीयप्रापणे तस्य णोनः इत्यनेन सूत्रेण णकारस्य स्थाने नकारादेशः भवति। नी इति अवशिष्यते। ग्राम नी। समीचीनं। कथयति अग्रे सत्सुदुष इत्यादिना क्विप्, सत्सुदुष दुःख इत्यादि सूत्रमग्रे पठिष्यते। तेन सूत्रेण क्विप् भवति। एष क्विप्
कृतप्रत्ययः सर्वलोपः अस्य भवति। कृदन्तत्वात् कृत्तद्धितसमासाश्च इत्यनेन ग्रामणी इत्यस्य प्रातिपदिकसंज्ञा भवति। अग्रे कथयति अग्रग्रामाभ्यां नयते ऋणो वाच्यः इति णत्वं खण्डपदत्वं वर्तते। अत्र अखण्डपदं नास्ति। ग्राम इति एकं पदं, नी इति अपरं पदं सम्पन्नम्। उपपदसमासः अत्र वर्तते उपपदमतिङ् इत्यनेन। एवं खलु। अतः प्रकृते नाम णत्वाय निमित्तं रेफः पूर्वपदे वर्तते। नैमित्तिकं तु नकारः अनन्तरं विद्यमाने नी इति पदे वर्तते। अतः णत्वम् अट्कुवाङ्नं वृषाभ्याम् इत्यादिभिः न प्राप्नोति। तदर्थं तत्र वार्तिककारेण वार्तिकमुच्यते। तच्च वार्तिकमस्माभिः अग्रे यद्यपि पठिष्यते, प्रकृते तु प्रसङ्गानुरोधेन तद् स्मृतं। किम् अग्रग्रामाभ्यां नयते रणो वाच्यः। अग्रशब्दात् यदा नी इति परतः भवति, अथवा ग्राम इति शब्दाच्च नी इति परतः यदा भवति पदं, यस्य च कुत्प्रत्ययेन अस्माभिः पदत्वं सम्पाद्यते, तदा णत्वं भवतु। यदा अग्रशब्दः पूर्वं भवति तदा अग्रणीः इति रूपं साध्यते। ग्रामशब्दः यदा पूर्वपदत्वेन भवति तदा ग्रामणीः इति प्रयोगः अपि साध्यते। समीचीनम्। कथयति हल्न्याबन्तत्वाभावान्न सुलोपः इति। ग्रामणी इति शब्दः न तु हलन्तः वर्तते, न च ज्ञन्तः वर्तते। अत्र यः कोऽपि स्त्रीप्रत्ययः नास्ति। आं, स्त्रीप्रत्ययस्य ङीप् ङीन् ङीष् इत्यादीनाम् इत्यादेः ई यथा दीर्घः श्रूयते, तद्वदत्र ई इति दीर्घः तु अस्ति ग्रामणी इत्यत्र। परन्तु तथापि प्रकृते स्त्रीप्रत्ययभूतः एषः ङी नास्ति, न च आप् अस्ति। टाप् चाप् डाप् इति एतेभ्यः लभ्यते यः आ इति, सोऽपि नास्ति। अतः अत्र ग्रामणी इति शब्दात् सुप्रत्ययः यः विधीयते तस्य च अपृक्तः एकः हल् रूपः प्रत्ययः यः तत्र स इति लभ्यते, तस्य हल्ङ्याभ्यो दीर्घात् सूतिस्य पृक्तं हल् इत्यनेन सूत्रेण लोपः न भवति। आम्, यदि तु हल्ङ्याभ्यः इति पदनिवेशः न क्रियेत तर्हि सूत्रं कथं स्यात्? दीर्घात् सुतिस्य पृक्तं हल्। तदा तु यस्मात् कस्मादपि परतः, यस्मात् कस्मादपि दीर्घात् परतः एतेषां लोपः भवेत्। प्रकृते अपि यः हल् भिन्नः वर्तते, ङी भिन्नः वर्तते, आप् भिन्नः वर्तते, ग्रामणी इत्यत्र विद्यमानः ईकारः, तस्यापि लोपः स्यात्। तथा चेत् ग्रामणी, नदी, गौरी इत्यादिवद् अनिष्टं रूपं पुल्लिङ्गे अपि लभ्येत, यस्तु नापेक्षितः। अतः तत्र हल्ङ्याभ्यः इति पदनिवेशः अथवा इति दलनिवेशः प्रकृतसूत्रे कर्तव्य एव इति। समीचीनम्। ततः अग्रे कथयति प्रत्युदाहरणान्तरम् उपस्थापयति। दीर्घात् किमिति अत्रापि विशिष्टः विचारः अस्ति। अस्मिन् प्रत्युदाहरणे अपि कथयति दीर्घात् इति कुत उच्यते। एवं किल, ज्ञापोः विशेषणं दीर्घात् इत्युक्तं तत्र च एकवचनत्वम् आर्षत्वेन साध्यते इति चाप्युक्तं। तथापि तत् कुतः उच्यते वा न वा इति चेत् तत्र कथयति। मूले पश्यन्तु, निष्कौशाम्भिः अतिखट्वः। यदि दीर्घात् इति नोच्येत
तर्हि निष्कौशाम्बिः अधिखट्वः इत्यादिषु अपि सुप्रत्ययस्य यः सकारः स इति व्यञ्जनं यत् लभ्यते अपृक्तसंज्ञकं तस्यापि लोपः स्यात्। निष्कौशाम्बि इति अनिष्टं रूपं स्यात्। प्रयोगस्थोपेक्षितः निष्कौशाम्बिः। अधिखट्वः इत्यत्र स् इत्यस्य लोपः स्यात्। अधिखट्व इत्येव प्रथमाविभक्तेः एकवचने अपि रूपं स्यात्, यस्तु नापेक्षितः। अतः निष्कौशाम्बिः अधिखट्वः इत्यादिषु तत्र सोर्लोपः यथा न स्यात् तदर्थं दीर्घात् इति वक्तव्यम्। परन्तु जिज्ञासा जायते, किं भोः निष्कौशाम्बि इत्यत्र तु इकारः अस्ति, ईकारः नास्ति खलु? ङी इत्यस्मात् लभ्यते यः ईकारः सः तु अत्र नास्ति खलु? अतः कथमिदं प्रत्युदाहरणाय स्वीक्रियते? एवं किल? एवमेव अधिखट्व इत्यत्र तु आप् न श्रूयते खलु? ह्रस्वः अकारः अन्ते श्रूयते, स च न आप्। तर्हि कथमिदं प्रत्युदाहरणाय स्वीक्रियते इति आक्षेपबुद्धिरुत्पद्यते अन्तः। परन्तु तथा न, यतोहि इतोपि अस्माभिः ज्ञातव्यं वर्तते अत्र। निष्कौशाम्बि इत्यत्र अन्ते इकारः खलु श्रूयमाणः वर्तते, सः ङीवेव अथवा ङी इत्येव, नाम स्त्रीप्रत्ययभूतः एव, तस्य ह्रस्वः जातः अस्ति। कथं जातः वर्तते तद्द्रक्ष्यामः प्रक्रियायाम्। एवमेव अधिखट्व इत्यत्रापि यः अकारः अस्ति श्रूयमाणः अन्ते सः आबेव, नाम टाप् चाप् टाप् इत्येतेषु एव कस्यचित् अंशः सः, परन्तु ह्रस्वं प्राप्तवान् वर्तते। कथं ह्रस्वं प्राप्तवान् वर्तते इति तु अग्रे ज्ञास्यते। तत्र कथयति व्याख्याता, पश्यन्तु। दीर्घात् किमिति ज्ञापोर्दीर्घत्व अव्यभिचारात् किमर्थं दीर्घत्वविशेषणमिति प्रश्नः। एवं खलु? भोः ङी इति आदौ एव दीर्घो भवति खलु ङकारस्य संज्ञा विधानात् परम्। आब् इत्यपि आदावेव दीर्घः भवति खलु, स्वाभाव्येनैव दीर्घो भवति खलु। एवं खलु? तर्हि तस्य कृते पुनः दीर्घः इति वक्तव्यं, दीर्घात् इति वक्तव्यं, किं प्रयोजनं वा न वा? व्यभिचारः एव नास्ति, कश्चन दोषः एव नाम तस्य दीर्घत्वे यः कोऽपि व्यभिचारः एव नास्ति, अव्यभिचारः वर्तते। व्यभिचारो नाम तस्य तयोः दीर्घत्वे कोऽपि दोषः एव नास्ति भोः, व्यभिचारः कश्चन दोषः। नाम तस्य दीर्घत्वे यः कोऽपि संशयः एव नास्ति, व्यभिचारः एव नास्ति, अव्यभिचारत्वं वर्तते। अतः किमर्थं दीर्घत्वविशेषणं प्रकृते दीयते इति प्रश्नः। दीर्घात् किम् इत्यत्र क्रियते प्रश्नः। एवं खलु? तर्हि समाधीयते तत्र निष्कौशाम्बिः अधिखट्व इति। उभयोः युगपद्विग्रहः उच्यते, युगपद्विचारः क्रियमाणः अस्ति व्याख्यात्र। पश्यन्तु, निष्क्रान्तः कौशाम्ब्याः खट्वाम् अतिक्रान्तः इति लौकिकविग्रहः अस्ति उभयोः। भवद्भिः इतोपि स्पष्टतया अयं विचारः यदि अवगन्तव्यः तर्हि टिप्पणीपुस्तिकायां पृष्ठस्य भागद्वयं कृत्वा मध्ये रेखां विधाय, रेखाविन्यासं मध्यतः विधाय एकस्मिन् पक्षे कौशाम्ब्याः इत्यस्य प्रक्रिया लिख्यताम्, अपरत्र च तत्र अधिघट्वः इत्यस्य प्रक्रिया लेखनीया। तर्हि निष्कौशाम्बिः इत्यस्य विग्रहः कथं, लौकिकविग्रहः कथं, निष्क्रान्तः कौशाम्ब्याः इति व्याख्यात्रा यः विग्रहः उक्तः सः तथैव।
अधिखट्वः इत्यस्य विग्रहः कथं? खट्वाम् अतिक्रान्तः इति। अस्य उभयोरपि अत्र अलौकिकविग्रहः क्रियते। अलौकिकविग्रहः व्याख्यात्रा नोक्तः तल्लिख्यतां स्पष्टतायै। आदौ निष्कौशाम्ब्याः इत्यस्य लिख्यताम्। कौशाम्बी ङसि पञ्चमी विभक्तेः एकवचनं। कौशाम्बी दीर्घ ईकारः तत्र ङि प्रत्ययस्य सकाशः लब्धः सः। कौशाम्बी ङसि निर् इति अलौकिकविग्रहः। अधिखट्व इत्यत्र अलौकिकविग्रहः कथं? खट्वा अम् अति। खट्वा अम् अति इति अत्र अलौकिकविग्रहः। अत्र उभयत्रापि तत्र कौशाम्बी अति नाम अत्र उभयत्रापि नाम विग्रहद्वयेपि सुब्लुक् भवति। ततः पूर्वं समासविधानं क्रियते। समासविधानं कैः क्रियते? तत्र वार्तिकद्वयं। निष्कौशाम्बी इत्यत्र समासविधानाय वार्तिकं भवति, तत्र व्याख्यात्रा उच्यमानं वर्तते। विग्रहे निरादयः क्रान्ताद्यर्थे पञ्चम्या इत्यनेन समासः उच्यते वार्तिकेन। इदञ्च वार्तिकं समासेषु पठिष्यते। ततः अत्यादयः क्रान्ताद्यर्थे द्वितीयया इति च वार्तिकान्तरम्। एतेन अतिक्रान्तः इत्यत्र समासो विधीयते। सम्यक् सुब्लुक् अर्थात् उभयत्रापि सुप् यः श्रूयमाणः वर्तते लौकिकविग्रहवेलायां तस्य सुपः लुक्, तस्य सुपः लुक्। का स्थितिः? कौशाम्बी निर् खट्वा अति। उभयत्रापि निर् अपि च अति अनयोः पूर्वप्रयोगः भवति। अर्थात् निर् इति पूर्वमागच्छति। निर् कौशाम्बी रेफस्य विसर्गः, तस्य षत्वं निष्कौशाम्बी। एवमेव अतिखट्वा इति स्थितिः जायते। तर्हि का स्थितिः लब्धा? निष्कौशाम्बी अतिखट्वा इति स्थितिः लब्धा। सम्यक्। तत्र कथयति गोस्त्रियोरुपसर्जनस्य इति ह्रस्वत्वम् ईषदेव सूत्रं लिखितं। समग्रं सूत्रं तु अग्रे पठिष्यते। गोस्त्रियोरुपसर्जनस्य एतेन ह्रस्वः विधीयते। निष्कौशाम्बी इत्यत्र यः ङीरूपेण अन्ते श्रूयमाणः वर्तते, तत्र ङी कथम् आगतः इति ज्ञानाय तु कौशाम्बी इत्यस्य रूपसिद्धिः अथवा तत्र ङी कथम् आगतः तत्तु स्त्रीप्रत्ययप्रकरणे विस्तरेण इतोपि तत्रैव स्फुटीभविष्यति। एवं खलु खट्वा इत्यत्र च टाप् कुतः आगतः अथवा आप् कुतः आगतः इत्यपि स्त्रीप्रत्ययप्रकरणे अनुपदमेव स्फुटीभविष्यति। एवं किल। तर्हि तत्र उभयत्रापि गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वत्वं विधीयते। इ इत्यस्य इ इति जायते, आ इत्यस्य अ इति जायते। इ इति ङी आसीत्, तस्य ह्रस्वः जातः। आ इति आप् आसीत्, तस्यापि ह्रस्वः जातः। सम्यक् कथयति अग्रे। अत्र ज्ञापोर्ह्रस्वत्वान्न सुलोपः इति। अस्माकं विचारस्तु कुत्र प्रवर्तते? क्व प्रवर्तते? दीर्घात् इति किमर्थम् उक्तम्? भोः, समासे क्वचित् अयं ङी अयं च आप् प्रक्रियाक्रमानुरोधेन ह्रस्वोऽपि दृश्यते। अतः यदि दीर्घात् इति विशेषणं न दीयेत आभ्यां, तर्हि यत्र एतौ ह्रस्वभूतौ स्तः तस्मात् परतः अपि सु इत्यस्य लोपः स्यात्। निष्कौशाम्बि अतिखट्ट इति अनिष्टं रूपं स्यात्। तदिदं न भवेत् इति एतदर्थं दीर्घात् इति विशेष्यदानं क्रियते इति भावः। सम्यक्। सन्ति अत्र अन्यान्यपि प्रत्युदाहरणानि। तानि प्रत्युदाहरणानि वयम् अग्रे पठिष्यामः।
अद्यतनपाठे तावत् एतावानेव विशेषो भवतु। अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अजन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे द्विषष्टितमः पाठः अथवा द्विषष्टः पाठः अथवा द्वाषष्टितमः पाठः अथवा नैव एवम् अथवा द्विषष्टः पाठः अथवा द्वाषष्टः पाठः नाम संख्या अभ्यासाय वदन्नस्मि। द्विषष्टितमः द्वाषष्टितमः द्विषष्टः द्वाषष्टः इति चतुर्धः प्रयोगाः अत्र भवन्ति, ये च तद्धितेषु पठिष्यन्ते। अत्रैव अस्माभिः एषः पाठः उपसंह्रियते। अयं पाठः अत्रैव सम्पन्नो भवति। नमः सर्वेभ्यः श्रोतृभ्यः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।